नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे। सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये। मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे। सायं ताण्डवसम्भ्रमाय जटिने सेयं नतिः शम्भवे। नित्यं स्वोदरपूरणाय सकलान् उद्दिश्य वित्ताशया। व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकबलतः त्वं शर्व सर्वान्तरः। तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम्। एको वारिजबान्धवः क्षितिनभो व्याप्तं तमोमण्डलम्। भित्त्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः। वेद्यः किं न भवस्यहो घनतरं कीदृग्भवेन्मत्तमः। तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः। कोककोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। रोधस्तोयहृतश्रमेण पथिकः छायां तरोर्वुष्टितो। भीतस्वस्थगृहं गृहस्थमतिथिः दीनप्रभुं धार्मिकम्। दीपं सन्तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा। चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम्।